శ్రీరామ్ రాజగోపాల్ విజయాన్ని కాంక్షిస్తూ వారి కుటుంబీకులు కౌన్సిలర్ రామలక్ష్మి, మాజీ కౌన్సిలర్ కొరకోటి సైదుల ఆధ్వర్యంలో ఆలయ ప్రధాన అర్చకులు శ్రీరంగం శ్రీనివాచార్యుల బృందం ఆధ్వర్యంలో విశేష పూజలు జరిపి హోమం నిర్వహించారు. వారి విజయం తథ్యమవ్వాలని భగవంతుని సేవలో కార్యకర్తలు, అభిమానులు పాల్గొన్నారు. भगवद्भागवत आचार्य सन्निधौ अस्मिन् वर्तमान व्यावहारिकतायाश्च पुष्पैः बृहस्पति प्रसूता स्थानमुञ्चन्तवम् असः नैवेद्यं समर्पयामि मध्ये मध्ये पानीयं समर्पयामि सर्वोपचारान् समर्पयामि मंगल नीराजन दीपं सन्दर्शयामि हिरण्यपात्रं मधो करणाय नमः सर्पनेत्राय नमः सुमुखाय प्रविष्टिताय नमः मध्यमेघलायां चण्डाय नमः प्रचण्डाय नमः भद्राय नमः सुभद्राय नमः विजयाय नमः धात्रे नमः विधात्रे नमः मूर्धमेघलायां रवीन्द्राय नमः रमकये नमः ओं हम यमाय नमः षण्वरुणदये नमः वरुणाय नमः वायुवे नमः शङ्कुटेराय नमः ओं ईशानाय नमः एतेन्द्रादयः दिव्याभरणवस्त्रसंयुक्ताः अग्निमुखादव्यातव्याः ओमवस्त्रं चिन्ताचरम् आज्येनाभिकार्य श्रीं प्रदेशमेकलापेक्षया किञ्चित् दीर्घान् श्रीधरं नृसिंह अयग्रीमन्त्रेरभ्यर्चयेत् ओं श्रीधराय नमः नृसिंहाय नमः अयग्रीवाय नमः अग्निशानगणयोरमग्नये नमः ईशानाय नमः ओं इति ज्वालयामि ओं इति शोभमुद्रया अमृते करोमि ओं रमग्नये नमः अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतं ओं रमग्नये नमः अग्निमावाह्य अज्ञानपात्रैः अक्षोदकं निक्षिप्य इन्धने प्रज्वाल्य ओं यं वायवे नमः इत्यग्निमुद्दीप्य आर्द्रपाणिना नखपृष्ठमदोषन्नग्नं प्रसमोह्य ओं रामहृदयाय नमः श्रीं सरस्वतीस्वहरं श्रीरहस्राय फट् ओं वासुदेवाय नमः ओं शङ्करधराय नमः प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं माहवनीयाय नमः गारावत्याय नमः दक्षिणाग्नये नमः सभ्याय नमः असदप्याय नमः दावारणाय नमः रत्नाग्नये नमः सप्तयिह्वाय नमः निधर्मगन्धिधर्वां साक्षमालाकमण्डलम् वीरासमेतं हैमां ब्रह्मानं तत्रचिन्तये त्वं ब्रह्मणे नमः इदमासनं त्वं ब्रह्मा भवाइत्यस्तार्गैः सम्पूर्णार्चनमस्तु ओं आज्यपात्रं धर्भास्त्रणे संस्थाप्य प्राविदगार्धमाज्यपात्रं हम विष्णवे नमः इति निरूप्य आप्यायस्वेत्यभिमन्त्र्य ओं नाप्याय स्वसमेते विश्वतस्य ममृष्टयं स्वभावाय सुसङ्गते कुण्डस्य उत्तरेन्दर्भानास्तीर्यते श्वङ्गारान् निरोक्यते स्वतिसृत्य ओमेदि पवित्रं लिङ्गस्यामूलेन दीप्तेन प्रसिजा तृप्तनिकरणं कृत्वा उत्तरतो धर्मकाण्डद्वयर्णैराजनं गत्वदामग्नप्रभूत्याद्यस्थालीं प्रदकृत्वाङ्गानाग्निना संयोज्य